श्री शिव रक्षा स्तोत्रम् अस्य श्री, श्री शिव रक्षा स्तोत्र मन्त्रस्य याज्ञवल्क्य ऋषिः श्री सदाशिवो देवता श्री सदाशिव शिव रक्षा स्तोत्र जपे विनियोगः चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरी विनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम् शिवं ध्यात्वा दशभुजम् शिवरक्षां पठेन्नरः गङ्गाधरः शिरः पातु पालमर्धेन्दुशेखरः नयनेमदनध्वंसि कर्णौ सर्पविभूषणः ग्राण पाँ पुराती मुखम पातु, पुरा पातु जगत्पति जिह्वां वागीशर पा कंधरां क्षिकंधर श्रीकंठ पा मे कंठम स्कधुरंधर भुजौ भूभार संहारा पिनाकदृक् हृदय शंकर पा झिरीजापति नाभिं मृत्युं जयः पातु कटिं व्याघ्रजिनाम्बरः सख्तिनी पातु दीनार्ता शरणागतवत्सलः ऊरू महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गाणि सदाशिवः येताम शिवाबलो पेताम रक्षाम यहा सूक्ति पठेत सभुक्तवा सकलान कामन शिवसायुज्ज्यम अपनुयात ग्रह भूत अपिशाचाद यहा त्रयलोक के विचरमति दूरा दाशुपलायन्ते शिवनामा अभयं करना मेधम कवचम पार्वती पते भक्त्याभिभर्त्यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षाम् यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत् इति श्रीयाज्ञवल्क्यप्रोक्त शिवरक्षास्तोत्रम् निर्वाणषट्कम् मनोबुद्ध्यहङ्कारचित्तानि नाहं न श्रोत्रं न जिह्वा न च घ्राणनेत्रे न च व्योमभूमिर्न तेजो न वायुश्चिदानन्दरूप शिवोऽहं शिवोऽहं न च प्राणसंज्ञो न वै वा सप्तधातुर्न वा पञ्चकोश न वाक्पाणिपादौ न चोपस्थपायु चिदानन्दरूपः शिवोऽहं शिवोऽहं न मे द्वेषरागौ न मे लोभमोहो मदो नैव मे नैव मात्सर्यभाव न धर्मेण चार्तो न कामो न मोक्षश्चिदानन्दरूप शिवोऽहं शिवोऽहम् न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थं न वेदा न यज्ञ अहं भोजनं नैव भोज्यं न भोक्ता चिदानन्द शिवोऽहं शिवोऽहं न मृत्युर्नशङ्का न मे जातिभेदः पिता नैव मे नैव माता न जन्म न बन्धुर्न मित्रं गुरुर्नैव शिष्यश्चिदानन्दरूप शिवोऽहं शिवोऽहम् अहं निर्विकल्पो निराकाररूपो विभुत्वाच्छ सर्वत्र सर्वेन्द्रियाणां न चासङ्गतं नैव मुक्तिर्न मे यश्चिदानन्दरूप शिवोऽहं शिवोऽहम्